शिवाय, ओम नमः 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 शिवाय। नमो महद्भ्यः। जीवनमेव नाटकम्, अस्मासु एकैकोऽपि तत्र पात्रधारी। इदमिदानीं मम सूत्रधारस्य पात्रम्। मम हस्ते किल सूत्रमस्ति, येन अस्मात् वर्तमानरणरणकात् द्वापरं प्रतिनयेयम्। आम्, जीवनमेव नाटकम्, तदिदं नाटकस्य अन्तर्नाटकम्। अत्र कस्य कस्य किं किं पात्रमिति मया तावत् परिचायनीयम्। पश्यत, तत्र भवान् अयमिह अस्य चलनचित्रस्य निर्माता श्रीमान् सुब्बरामरेड्डी महोदयः। केवलं यस्य औदार्येण एतादृशमपि चित्रं शक्यनिर्माणमासीत्। अयमपरः महानुभावः विद्यावाचस्पतिरिति प्रथितयशाः श्रीमान् बन्नञ्जे गोविन्दाचार्यः, यः भगवद्गीतायाः चित्रीकरणे अनन्याम् आसक्तिं निरुह्य समग्रं साहित्यं विरचय्य निर्देशकेन सह अहोरात्रं परिशश्राम। अयमिह राष्ट्रप्रशस्तिविजेता विख्यातः छायाग्राहकः श्रीमान् मधु अम्बट् महोदयः, यस्य कौशलं काञ्चन अपूर्वामेव छायाग्रहणशैलीं परिचाययति। अयं चित्रस्यास्य कलानिर्देशकः राष्ट्रप्रशस्तिपात्रं श्रीमान् पी कृष्णमूर्तिः। अयं चित्रस्यास्य सङ्गीतनिर्देशकः राष्ट्रप्रशस्तिविजेता विख्यातः डाक्टर् बालमुरुलीकृष्णमहोदयः। चित्ररसिकानां सङ्गीतसुधां पाययामास। रङ्गायणस्य प्राचार्यः श्रीमान् बी वी कारन्तमहोदयः अपूर्वतमं पूरकसङ्गीतं निर्दिदेश। ध्वनिमुद्रणे परिणतः तन्त्रज्ञः श्रीमान् के एस् कृष्णमूर्तिः। सङ्कलनतन्त्रज्ञः श्रीमान् नञ्जुण्डस्वामी महोदयः। वेषभूषणप्रसाधनेषु कुमारी कल्पना अय्यर्। स्थिरचित्रणतन्त्रज्ञः श्रीमान् दिल्ली बहद्दूर्। अयं निर्माणप्रबन्धकः श्रीमान् बीवी मञ्जुनाथः। तथा स्वर्णवेलुपिळ्ळै च सहचक्रुः। सहनिर्देशने राष्ट्रप्रशस्तिविजेता के एस् एल् स्वामी। चित्रनाटकस्य रचयिता निर्देशकश्च श्रीमान् जी वी अय्यर्। वदन्ति भवन्तः अवसितं किल ते कार्यम्, इदानीम् आरभ्यतां भगवद्गीता इति। मा तावत्, आदौ युगादस्मात् द्वापरं प्रति गन्तव्यम्। आयातमया सह दूरं, इतोपि दूरं।
ಧರ್ಮರಾಜ ಮೂರ್ತೋ ಧರ್ಮಾವತಾರೋ ಭವಾನ್ ಕೀರ್ತಯಿಷ್ಯತಿ ಭವಂತಂ ಭಾವಿ ಜನತಾ ಶಕಪುರುಷ ಇತಿ ಭವಾನ್ ರಕ್ಷತಿ ಸ್ಮ ಧರ್ಮಂ ಸರ್ವಾತ್ಮನ ಆಚರತಿ ಸ್ಮ ಚ ಅಕೈತವೇನ ಸಂಪ್ರತಿ ಯುದ್ಧಮುಪಸ್ಥಿತಂ ಕೋ ಭವತೋ ನಿರ್ಧಾರಃ ಲಾಂಗೂಲಚಾಲನಂ ಕ್ಷ್ವೇಡ ಪ್ರತಿವಾಚೋ ವಿವರ್ತನಂ ದಂತದರ್ಶನಮಾರಾವ ತತೋ ಯುದ್ಧಂ ಪ್ರವರ್ತತೆ ತತ್ರ ಯೋ ಬಲವಾನ್ ಕೃಷ್ಣ ಜಿತ್ವಾ ಸೋತಿ ತದಾಮಿಷಂ ಏವಮೇವ ಮನುಷ್ಯೇಷು ವಿಶೇಷೋ ನಾಸ್ತಿ ಕಶ್ಚನ ಏವಮೇವ ಮನುಷ್ಯೇಷು ವಿಶೇಷೋ ನಾಸ್ತಿ ಕಶ್ಚನ ನಹಿ ನಹಿ ನೇಚ್ಛಾಮಿ ಯೋದ್ಧುಂ ಕ್ಷುದ್ರಸ್ಯ ಭೂಮೇ ಶಕಲಸ್ಯ ಕೃತಿ ಕಥಂ ಭೀಮಸೇನೋ ಮನ್ಯತೆ ಯಥಾ ಅಗ್ರಜೋ ಭಣತಿ ನೀಚೈರ್ಭೂತ್ವಾ ಅನುಯಾಸ್ಯಾಮೋ ವಯಂ ದುರ್ಯೋಧನಂ ನೃಪಂ ಮಾ ಭೂತ್ ಯುದ್ಧಮಸೃದಿಗ್ಧಂ ಮಾಸ್ಮನೋ ಭರತಾನಶ್ಯನ್ ಆಶ್ಚರ್ಯಂ ಕಿಂ ಭೀಮೋಪಿ ಬಿಭೇತಿ ಶೋಭತೆ ಪರಿಹಾಸಃ ಕೃಷ್ಣೆ ನಹಿ ನಭಯಂ ಭೀಮಸ್ಯ ನಿಕಟೇಪಿ ಚರತಿ ಅರ್ಜುನ जानामि भोः यत्किञ्चात्मनि कल्याणं संभावयसि पाण्डवा सहस्रगुणमप्येतत् त्वयि संभावयाम्यगम् इच्छतु मावा युद्धमवर्जनीयं भाति भवतः सन्नद्धाः अस्मिन् युद्धे महावीर त्वयि भारः समाहितः द्रौपदी ज्ञातुमिच्छामि ते हृदयं येन निर्धारः भण किं साम्प्रतं युद्धं आहो शान्तिः ये दुर्योधनम् नीचैर्भूत्वा अनुयास्यन्ति ननु मयानुभूतम् राजसभायाम् असह्यमवमाननम् विस्मरेरपि ते न पुनरहम् मन्ये अवधीरणाभग्नस्य मानिनी हृदयस्य वेदनाभरं भवान् अवगच्छति इति पिता यात्स्यते वृद्धा
सह पुत्रै महाबलै। अवधत्स्व प्रिय भगिनी, नायं विफलो भवति तवाश्रुकणः, इयं नान्दी भवति कौरव नारीणाम् अश्रुपात परम्परायाः। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः, मामका पाण्डवाश्चैव किमकुर्वत संजय। संजय, त्वरते मम मनः श्रोतुं विजयवार्ता। मम अन्तरङ्गमेव कुरुक्षेत्रं जातम्, प्रवृत्तम् अन्तर्युद्धम्, विजयस्तु त्वदायत्तः। संजय, त्वदायत्तः। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यं उपसङ्गम्य राजा वचनमब्रवीत्। प्रतिज्ञातं मया मातुः सविधे, आत्मसमर्पणेनापि कुरुराज्यं रक्षामीति। तेनेदं बहुतरमप्रियं द्रष्टव्यमापतितम्। त्वं तु पाण्डवैः सह युद्धाय सन्नद्धः, एष इदानीं स्थिरो भव। अहमस्मि ते पृष्ठगोपः, सह च सन्ति महारथाः द्रोणः अश्वत्थामः पुरिश्रवाः जयद्रथादयश्च। आचार्य भीष्म, विस्मृतं मे नाम महारथेषु? नहि नहि, कथं विस्मरेयम्? समानः किल आवयोर्गुरुः भगवान् भार्गवः। जानामि त्वां, सम्यक् स्मरामि च। तर्हि न ते सम्प्रतिपत्तिर्मम पौरुषे? सत्यं, कुरुशापेन ग्रस्ततेजसं कथं महारथेषु गणेयम्? पराकाष्ठेयम् अवधीरणायाः अशक्यं सोढुं, नाहं चापमारोपयामि यावदयं ध्रियते युद्धे जीर्णवृद्धः। पितामह, भृशम् उद्वेजितः कर्णः, अस्थाने चेयमवधीरण, किं करोमि? उभयतः पाशारज्जुः, एहि शकुने कर्णस्तावत् सान्त्वयितव्यः। श्रुतं त्वया तदिदं भीष्मस्य सहजं रूपं, सदा पाण्डवान् समर्थयते। सुकरमभविष्यत् यद्याचार्यद्रोणः सेनापतिरभविष्यत्, यहि तमेव सान्त्वयामः। आचार्य, अस्माकं विजयः भवदस्त्राधीनः। श्रेयोस्तु। विजयताम् विजयताम् भीष्मरक्षिता दुर्योधनसेना।
किं भगवान् कृष्णः स्वयं युद्धारम्भं घोषयति। सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युत यावदेतां निरीक्षेयं योद्धुकामान् अवस्थिता कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योज्यमानाम् अवेक्षेहम् ययेते अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः पश्येतान् कुरून् समवेतान् करिलाञ्छनान् भीष्मद्रोणमुखानेतान् सर्वानपि महीक्षितः प्रमुखे पार्थ पश्येतान् समवेतान् कुरूनिह ಅರ್ಜುನ ವತ್ಸ ಇಮೋ ಕೋಮಲೋ ಭುಜೌ ಚಾಕಿನ ಕರ್ಕಶೋ ಭವೇತಾಂ ಯಥಾ ರಕ್ಷೇತಾಂ ಸನಾತನಂ ಧರ್ಮಂ ಅಪಿ ಕುಶಲಿ ಗಾಂಗೇಯಃ ಆಚಾರ್ಯ ಪ್ರಣತೋಸ್ಮಿ ದುರ್ಯೋಧನ ಇಮೌ ಮಮ ಪೌತ್ರೋ ಕುರುವಂಶಸ್ಯ ಭಾವಿ ಭೂಭುಜು ತಾವಿಮೌ ಭವತಾ ಶಿಕ್ಷಣೀಯು ಯಥಾ ಮಹಾರಥೋ ಸರ್ವಾಸ್ತ್ರ ಕುಶಲೌ ಭೂಯಾಸ್ತಾಂ ಪ್ರಯತೆ ಯಥಾಶಕ್ತಿ ಕಿಂತು ಏತೆ ಭ್ರಾತರಃ ಪ್ರೌಢಾ ಭೂತ್ವಾ ಇದಿ ಪರಸ್ಪರಂ ಕಲಹಾಯೇರನ್ ಕಾತರ್ಹಿ ಕುರುರಾಜ್ಯಸ್ಯ ಕಥಾ ಅಂತತಶ್ಚ ದೇಶಸ್ಯ ಅಜಾನೀಮಃ ಕುತ್ರ ಗಚ್ಚಾಮಃ ಕರ್ತವ್ಯಮಿತಿ ಕ್ರಿಯತೆ ಫಲಂತೋ ದೈವಾಯತ್ತಂ ಧನ್ವಿನಾಂ ಅದ್ವಿತೀಯೋ ಭವಿಷ್ಯಸಿ ಸಾಧು ಸಾಧು ವತ್ಸ ಹಾ ಕೃಷ್ಣ ಹಾ ಜನಾರ್ದನ ಮಹಾನುಭಾವ
सिंहासनस्य कृते कृष्ण कथम भीष्ममहं संखे द्रोणं च मधुसूदन इषुभि प्रतियोचामि न च श्रेयोनुपश्यामि हत्वा स्वजनम् आहवे न कांक्षे विजयम् कृष्ण न च राज्यम् सुखानि च किन्तु राज्येन गोविन्दा
किं भोगे जीवितेन वा कुतस्त्वा कश्मलमिदं विषमे समुपस्थितं अनार्य जुष्टमस्वर्ग्यं अकीर्तिकरं अर्जुन क्लैव्यं मास्मगमः पार्थ नैतत्त्वयुपपद्यते शूद्रं हृदय दौर्बल्यं जग्वोत्तिष्ठ परंतप किं कोऽपि शोचति सूर्योस्तं गतैति प्रभातस्य हि नान्दी निशा प्राज्ञोऽसि पार्थ पश्य किं जीवनं को मृत्युः न हि किमपि सर्वात्मना नश्यति विकारमाप्नोति केवलं बुद्बुदा इव सलिले क्रियते विपरिवर्तते च शरीरं जीवनमेव नान्दीपद्यं मृत्युनाटकस्य देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः तथा देहान्तरप्राप्तिः धीरस्तत्र नमुष्यति न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे व्यर्थमिदं यन्मृतमनुशोचन्ति प्रतिक्षणं हि जीवन् म्रियते संहारोऽपि सृष्टिक्रियाया एव रूपान्तरम् सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्ता ते होरात्र विदो जनाः सृष्टिरेव दिनं संहार एव रजनी द्वात्रिंशदधिकचतुश्शतानि कोटयो वर्षाणां युगचक्रसहस्रमानं तावन्तं कालं सृष्टिः प्रवर्तते ततस्तावान् प्रलयकालः ततहो रात्रं हिरण्यगर्भस्य एवं चतुष्षष्ट्यधिक अष्टशतकोटिवर्षमितैः दिनैः शतं वर्षाणि तदायुः लयस्य अष्टमो भागः सृष्टेः अरुणोदयकालः ततः क्रमिका सृष्टिः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यः रागमे रात्यागमे प्रलीयन्ते तत्रैव अव्यक्त संज्ञये प्रकृति यथा पूर्वं सर्वं कल्पयति पिण्डाण्डं च ब्रह्माण्डं च सृष्टिः संहारश्च नित्यसङ्कल्पस्य इच्छामनुगच्छतः इयमनादिरनन्ता
विश्वात्मनो लीला आकाशादपि महत् जलधेरप्यगाधम् मृत्योः अमृतादपि निगूढतमम् जगति ततमपि ततो विलक्षणं यत्र वाचो न प्रचरन्ति तदचलम् अस्पन्दम् आनन्दमात्रम् शान्तैव निस्तरङ्गो जलधिः अशब्दम् अस्पर्शम् तमसः परस्तात् नो सदासि कदाणि नासीद्रजो नो व्योमापरो यत् किमावरीवः कुहकस्य शर्मन् अम्बः किमासीत् गहनं गभीरम् मस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् ततो बन्धुमसति निरविन्दन् हृदि प्रतीक्ष्या कवयो मनीषा सतो बन्धुमसति निरविन्दन् हृदि प्रतीक्षा कवयो मनीषा तिरश्चीरो विगतो रश्मिरेषा अधस्विदासीत् उपरिस्विदासीत् हेतोरासन् महिमानासन् महा अवस्थात् परस्तात् को अस्थावेद कैः प्रवोचत् कुत जाता कुत इयं विसृष्टिः अर्वादेव अस्य विसर्जने अथातो वेद यत बभूव यदा बभूव यदि वा दधे यदि वा यो अस्याध्यक्षः यदि भाः सदृशी सा स्यात्
भासस्तस्य महात्मनः आत्मन आकाशः सम्भूतः आकाशाद्वायोः वायोरग्निः अग्नेरापः अद्यः पृथिवी पृथिव्याकोषधया कोषदेव्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् केशवोऽस्त्विष्टकामधुक् इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्ते स्तेन एव सः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्ते स्तेन एव सः अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवम् विद्धि ब्रह्माक्षरसमुद्भवम् ब्रह्मोद्भवम् विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतम् ब्रह्मा नित्यम् यज्ञे प्रतिष्ठितम् सर्वगतम् ब्रह्म नित्यम् यज्ञे प्रतिष्ठितम् एवम् प्रवर्तितम् चक्रम् नानुवर्तयति हयः एवम् प्रवर्तितम् चक्रम् नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघम् पार्थ स जीवति अघायुरिन्द्रियारामो मोघम् पार्थ स जीवति अर्जुन दृष्टस्त्वया दिव्येन चक्षुषा सृष्टिविकासः मन्ये सम्प्रत्यवगतम् यदस्य विश्वस्य मूलम् काचन निरन्तरा शक्तिः यया प्रवहति जीवनस्रोतः इमं विवस्वते योगम् प्रोक्तवान् अहमव्ययम् विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजऋषयो विदुः सकाले नेगमगदा योगो नष्टः परन्तपा सर्वग्रासी कर्मचक्रम् सृष्टिरेव महान् कर्मयोगः केचित् अजायन्त अन्ये जायन्ते अपरे जनिष्यन्ते सेयं सन्ततिवाहिनी युनक्ति भूतञ्च भव्यञ्च
सृष्टिरियम् इष्टिदीक्षा मरणमवभृतः पश्य प्रथमं प्रज्ञाबलं ततो बाहुबलं ततः कृषिर्वाणिज्यमिति जीविकासरणिः चरमाच शुश्रूषा अयमेव मनुष्यपदं लभते यः शुश्रूषते केचित् प्रज्ञया शुश्रूषन्ते केचित् बाहुभ्यां केचित् जीविका निष्पादनेन केचित् केवलं शुश्रूषन्ते न स मनुष्यो भवति यो न शूद्रो भवति यो न शुश्रूषते शुश्रूषा हि मनुष्यधर्मः चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य अकर्तारमव्ययम् स एव कर्मयोगी यः कुर्वन्नेव न लिप्यते तस्य कर्मैव यज्ञः आत्मा यजमानः श्रद्धा जाया शरीरं समित हृदयं यूपः कामः आज्यं क्रोधः आहुतिः मरणमेव अवभृतः ऊर्ध्वमूलम् अधःशाखम् अश्वत्थम् प्रागुरव्ययम् ऊर्ध्वमूलम् अधःशाखम् अश्वत्थम् प्रागुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् ते शरीरं पञ्चभूतमयं यथा पिण्डाण्डं तथा ब्रह्माण्डं तदन्तः निरवधिशक्ति विश्वचैतन्यं परिस्फुरति स्वयमविकारी एकायनोऽसौ द्विफलस्त्रिमूलः चतुरसः पञ्चशिवः षडात्मा सप्तत्वगष्टविटपो नवाक्षः दशच्छदो द्विखगो ह्यादि वृक्षः येषोऽश्वत्थः सनातनः नश्वोऽपि तिष्ठति अथाप्यस्य नान्तो न चादिः सृष्टिविकासस्य नर एव पराकाष्ठा तर्हि न कापि नरादप्युत्कृष्टा सृष्टिः आम् नर एव चरमः सृष्टिविकासः कस्तावन्मे जीवनधर्मयोगः कुरु लोकशुश्रूषाम् यल्लब्धं तेन तृप्य कर्मचक्रं फलमवश्यं प्रसूते किं दुःखजनन्या गृध्नुतया सुखं यापय जीवनम् असङ्गेन भगवदाराधनम् इति क्रियते शुश्रूषेति क्रियते कर्तव्यम् इति क्रियते तत् कर्म यज्ञमयं भवति न तत्र अहंता न च ममता तदेव तत्त्वज्ञानस्य क्षेत्रम् पश्य गात्रमिदं पञ्चभूतमात्रम् भूतानि च केवलं परार्थानि भवन्ति वायुर्वाते न स्वार्थम् ज्वलत्यग्निः न स्वात्मप्रकाशनाय वहति जलं न स्वतृषा निवृत्त्यै पृथिवी च आकाशश्च मातापितराविव सर्वं धत्तः परार्थं जीवन् महान् भव अहं सर्वस्य जगतः निदानं भवानि दुर्योधन कामस्त्वं दुर्जयो हि कामः अतस्त्वं दुर्योधनः रजोगुणप्रभवस्त्वं मृषामोहजाले मा निमज्जीः प्रयतस्व मानवकुलसमुद्धरणाय काम एव कमनीयं जीवनतत्त्वं काम एव कमनीयं जीवनतत्त्वं नायमस्य सर्वस्य धर्मः यत् परार्थमेव जीवनमिति स्वार्थं हि जीवनम् सर्वोऽपि ह्यात्मानं सुखं जीवन्तमिच्छति यः प्रतिकूलस्तस्मै क्रोधोऽहं प्रज्वलामि
नायं मम दोषः कथमहं दूष्ये यद्यन्ये पराध्यन्ति। ओ आकर्णय कर्ण क्रोधस्त्वं तत्त्वदर्शनेन धर्मो निर्णीयते अधर्मोपि धर्मैव भाति धर्मोप्यधर्मैव क्रोधोऽयं त्वामेव दहति यावदवगच्छसि सर्वापि दैवी सम्पत् क्रोधेन परास्ता। किं शास्ता देवान्तिमो निर्णयः किं कर्मसु न स्वतन्त्रो जीवः मम चिन्तन सरणिरपि भवदुदञ्चिता ननु सर्वमपि विश्वं मदीयं ममैव भोगाय सर्वमिदं ममैव नाहं किञ्चिदपि तद्यामन्यस्मै कस्मैचन सर्वमिदं ममैव नाहं किञ्चिदपि तद्याम् अन्यस्मै कस्मैचन सर्वा पृथिवी मदीया ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भूञ्जीथाः मा गृथः कस्य स्विद्धनम्। ओ जयद्रथः मूर्तो लोभस्त्वं त्वां प्रलोभयन्ति मात्रास्पर्शाः सर्वेन्द्रियमोहनाः यतमानस्तत उद्गच्छ यदुक्तं तदेव रोहति यल्लब्धं तेन सन्तुष्य। नो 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 किम् उपमर्दः इन्द्रियभोगस्य परित्यागो भोगभाग्यस्य नहि नहि सर्वथा नहि नाहं तादृङ् मूर्खो यः सिद्धमन्नं परित्यज्य बुभुक्षया बिभिक्षति अहं प्रभवामि भोगो हि जीवनफलम् आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया ममैवेदं सर्वं भोगजातं सर्वापि समृद्धिः। ओ धृतराष्ट्रः जात्यन्धो मोहस्त्वं विनाशस्य पन्थानम् अनुपतसि। सुदृढमिदं गात्रं पटूनि चेन्द्रियाणि उत्साहपरिणद्धं च जीवनं दोहि नाम मद्विनाशस्येष्टे अहमेव प्रभविष्णुः सर्वत्र। ओ दुःशासनः ननु मूर्तो मदस्त्वं न कोऽपि तव शासनस्येष्टे अतो दुःशासनो मदः मा तावदावरीः दुर्विनयमेधसा मेधाम्। आम् मदोऽस्मि एषु प्रतीकारं करोमि ये माम् अवजानन् नाशयामि तेषां निःशेषं कुलं। शकुने मत्सरस्त्वं कस्सन्देहः कामः क्रोधो लोभो मोहो मदो मत्सरश्चेति ममाजानबन्धवः न मृष्येयं तानहं य एतान् प्रद्विषन्ति। सन्ति इमे षट् अन्येऽपि भवन्ति पञ्चपरिपन्थिनः। पञ्चपरिपन्थिनः? आम् अन्येऽपि पञ्च भीष्मः शब्दतन्मात्रा द्रोणः स्पर्शतन्मात्रा कृपः रूपतन्मात्रा शल्यः रसतन्मात्रा अश्वत्थामा गन्धतन्मात्रा। विजयः एतेषाम् एकादशानाम् अहमेकाके कथं विजयेय?
एते हि पांडवाः मम पंच प्राणाः अहम् विश्वात्मा सदा त्वया सह तिष्ठामि अरे नर स्थिरो भव स्मरात्मनः सहजाया शक्तेः शमो दमस्ति तीक्षा करुणा सत्यमर्जवमिति इमे धर्मास्त्वां परितो रक्षन्ति निश्चितमिदं यतो धर्मस्ततो जयः भूतशक्तिरेव परम यस्या वयं प्रभव क्रियाशीलतैव धर्मो नाम सत्यं भौतिक कर्तव्यं विस्मृत्य व्यर्थमिदं परमार्थ चिन्तनम् आयात सहैव नाशयामोऽस्मत् प्रतिरोधि जातम् आयात सहैव अरे एते अग्रजा आयान्तु आयान्तु सर्वे वयं सुरक्षिताः पश्यामः कीदृशीं दशां गता अस्मत् सहजा इति यामः पश्य पतितानि शरीराणि अन्तश्चैतन्यम् अविनाशि यद्विपरिणमते न तदविनाशि यत् स्थिरं न तद्विपरिणमते न हि देहेन चैतन्यं परिच्छिद्यते नक्त्वेवाहं जातुनासं नत्वं मे मे जनाधिपाः नक्त्वेवाहं जातुनासं नत्वं मे मे जनाधिपाः न चैव न भविष्यामः न चैव न भविष्यामः सर्वे वयमतः परम् अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्त निधनान्येव तत्र का परिदेवना किमद्यापि विषीदसि विषज्जसे उत्पाटय मोहम् आशी विषस्येव विषदशनम्
चंचलं कृष्ण प्रमाथि पदवदृढं तस्याहं निग्रहं मन्ये वायुरिव सुष्करम्। किमधुनापि विफलोऽसि बन्धुस्नेहेन मोहेन तानतीत्य बहुदूरं निर्गतः असङ्गसमिद्धेन केवलं ज्ञानमार्गेण शक्यम् औन्नत्यम् आरोढुम्। असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन गृह्यते। संसारिं भजकं सारिं प्रकृति विहारिं प्रणव मुरारिं हरि संसारिं भजकं सारिं प्रकृति विहारिं प्रणव मुरारिं हरि संसारिं भजकं सारिं मधुलोलं कमलाक्षं भुवनत्रयपालं कमलाबिम्बाधर मधुलोलं कमलाक्षं भुवनत्रयपालं कमलासनमुखवन्दित पादं भज परिहित निज भज कविशालं कमलासनमुखवन्दित पादं भज परिहित निज भज कविशालं हरि संसारिं भजकं सारिं प्रकृति विहारिं प्रणव मुरारिं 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 हरि संसारिं भजकं सारिं प्रकृति विहारिं प्रणव मुरारिं। कल्याणतरं रूपं कुरुते स्वयं वरं कल्याणतरं रूपं कुरुते स्वयं वरं कल्याणतरं रूपं कुरुते स्वयं वरं आ
आस्वादय निजदायम् पायम् पायम् रतिनिर्वृतिमनुभव निरपायम् उपरि गन्तव्यम् कथन्नु गच्छसि निरुद्धः पन्था हिमपातेन अपायकारी तत्र गमनम् न कोऽपि तत्र न कोऽपि विना अनाहतम् कथं स तत्र दिव्यदेहः सः न सद्बुद्ध गम्यते उपरि केदारं प्रति किं तत्र हिमशीतलं विमलवारी सरः गौरीकुण्डं नाम त्वं कुत्रचि गमिष्यसि उपरि उपरि गन्तव्यम् कथन्नु गच्छसि निरुद्धः पन्था हिमपातेन अपायकारी तत्र गमनम् न कोऽपि तत्र न कोऽपि विना अनाहतम् कथं स तत्र दिव्यदेहः सः न सज्जते क्वापि न वस्ते नाश्नाति न किमपि अपेक्षते
तम वशी चकार हे आढ्यैव भाति साधुरिव भाति किं नश्रुता कथा साधोः उलटायाश्च शृणुत तावत् क्वचित् देवमन्दिरे कश्चन साधुर्वसति स्म निकटे च कुलटा वसति निरीक्षते स्म साधु स पश्यति स्म बहून् कामलम्पटान् गणिकागृहं प्रविशतः स ताम् आहूय बोधयति स्म तस्याः वृत्तेः दुरन्तताम् सा पश्चात्तापदीना भगवन्तं प्रार्थयति स्म क्षमस्व माम् अभागिनीम् इति हंत पुनर्नत्यजति कुलटावृत्तिम् तत् कामुकान् गणयति स्म साधुः पाषाणखण्डं निक्षिप्य शिलाराशिः क्षयलोपमोऽभूत् तामाहूय दर्शयति स्म अयन्ते पापराशिः सा पश्चात्तापदग्धा विदीर्णहृदया मृता उलटः जगाम स्वर्गं साधुस्तु नरकम् यमस्तामाः अयि पुण्यशीले यद्यपि त्वं पापमलिने देहे न्यवसः मनस्तु सदा पवित्रमासि अपावृतं ते स्वर्गद्वारम् अयि साधो त्वं पुनः सर्वदापि कुलटागृहे निविष्टचक्षुः तामेव स्मरन्नासी नरकं ते शरण एवं तयोः कथा आवसीता यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति
चित्तेन चराचर निरीक्षणम् चराचर निरीक्षणम् क्रोधं लोभं मोहं मतं च मत्सरं च षडप्यरीन् स्वाधिष्ठानम् अतिक्रम्य जिगमिषति मणिपुरम् भोः शब्दस्पर्शरूपरसगन्धाः पञ्चतन्मात्राः अनुसरततम् पश्यामि अतिक्रम्य भवतः कथं यास्यति इति किं तीर्थसञ्चारी भवान् किं तथा दृश्ये सत्यं कुत्र अवस्थानम् अनिश्चितम् अवस्थानम् एहि तर्हि ममाश्रमपदं न खलु कश्चित् उपद्रवः ध्यानयोगे निरूढो नोपद्रवैरभिभूयते किं फलं ध्यानयोगस्य अहन्तायाः परीक्षया तत्कृते कुत एतावान् परिश्रमः मम तु भाति मृषैवायं ब्रह्मवादः किं जानासि मृषापदार्थं तन्मृषा यद्विकारपदं सृष्टिरियं जीवस्वभावविकासाय भवति इदं शरीरं चेतनस्य क्षेत्रं तत्र हि बीजमुप्यते फलानि च आचीयन्ते अन्यथा वितथमे वेदम् इदानीं वर्तते क्षणेन विपरिवर्तते क्षणान्तरे न भवति ब्रह्म तु न तथा सदातनं सर्वगतम् अविकारि च जगदिति जीवा इति परं ब्रह्मेति त्रिपुटी परिज्ञानमेव ध्यानयोग सर्वस्वम् अन्तः प्रविश्य द्रष्टव्यम् तावत् न किमपि सृष्टिरहस्यं विज्ञायते किं न निष्क्रमणमिच्छसि निरन्तरादस्माज्जन्ममृतिचक्रात् अस्ति विश्वासः पुनर्जन्मनि कः संशयः अदृश्यं चैतन्यं पूर्वदेहं जहत् प्रविशति देहान्तरम् एते प्राणाः एतानि भूतानि एतदन्तःकरणं चैतन्यमन्तर्निबध्नन्ति अनिवार्यं पुनर्जन्म यावदेतैः न मुच्यते सैषा निरन्तरा प्रक्रिया पुराकृतं वर्तमाने फलति वर्तमानं भविष्यति फलति यो विजयते प्रकृतिं स नूनं जगच्चक्रमतिक्रामति अतिक्रम्य स्वानन्दे अवतिष्ठते अधिगन्तव्यं मया पिधत् तर्हि परीक्षे तावत् जानासि प्लवितुं जानामि प्रयतस्व प्लवितुं प्रतिप्रवाह मा निमज्जीहि यदि पारं गच्छसि जितं त्वया तदा पश्यसि मणिपुरं यदि न पारयसि हतोसि Thank you.
जानामि जानामि सर्वे धूर्तायुरं तापसवेशेन मां वञ्चयितुम् आगताः अपसरत अपसरत हित्वा मामेकाकिनम् त्रिभिर्गुणमयै भावै एभिः सर्वमिदं जग त्रिभिर्गुणमयै भावै एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरोति ते मामेव ये प्रपद्यन्ते मायामेतां तरोति ते सेयं जागृतिः नरस्य मूलाधारशक्तिः कपाटं उद्घाटितम् अस्य मूलाधारस्य जागर्ति च जीवशक्तिः
सूतम् राजसभामानीये मानवती एकं भर्तारं भजते इयं त्वनेक वशगा कुलटैव कथं स्वयं पराजितः पत्नीं पणते पुत्री अनवसरोयं वादस्य अतंत्रावयं न धर्मराजः कदापि धर्मादपैति पुच्छ तमेव ते पतिं धर्मराजं सभनतु मानयामि तस्य निर्णयम् अयम् अवकाशः अहंतायाः आविष्करणे कुरुतां विवसनां अपावृणु
तस्याः रहस्यमान्तरम्। किमिदम् अपह्रियते कुलवधोमानः पश्यत्स्वेव कुलवृद्धेषु किमिति कोऽपि न व्याहरति कोऽपि न रुणद्धि अप्यनुमतमेतत् ज्ञानिनः पितामहस्य आचार्यद्रोणस्य महाराजस्य च धिगेतान् धिगेतान् धिगेतेषां मौनस्य कृष्ण किमिदमापतितम् पांचाली प्रकृतिस्त्वं विश्वस्य मूलं प्रकृतिशोधे मानवस्य सहजं कुतूहलं दुःशासन सदृशा दुरात्मान इव बहवो विज्ञानिनोऽपि त्वाम् अपावरयितुं प्रायतन्त प्रयतन्ते प्रयतिष्यन्ते च एकैकं वसनम् अपावृत्य नग्नीकृतां त्वां मन्यन्ते त्वं तु अपरमपरं वसाना परिहससि ता अक्षयं ते वसनं न कोऽपि त्वाम् अपावरयितुं प्रभवति किमुतायं दुरात्मा तव आन्तरं रहस्यं कदापि नापावृयते सदापि निगूढैव त्वम् अक्षयाम्बर नग्नीकृता मया प्रकृतिः वार्यते अवसिता कुरुकुल कथा क्षम्यतां पांचाली वरं वरय यदिच्छसि अदासो भवतु धर्मराजः द्वितीयं वरया अदासा भवन्तु भीमादयोऽपि तृतीयं वरया नातः परं किमपि वरणीयम् मोचिताः पतयः ज्यायतो विषयान् पुंसः संगस्तेषु भजायते संगात् संजायते कामः कामात् क्रोधो भिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् विनश्यति बुद्धिनाशात् विनश्यति अर्जुन इन्द्रियाणि बहिर्मुखानि
बहिरेव परिभ्रमन् न जातु परमार्थं प्रभवन्ति द्रष्टुं प्रिया भासेषु श्लिष्यन्ति मुह्यन्ति च क्वचित् अप्रिय भ्रांत्या उद्विजन्ते च रुध्यन्ति च सर्वान् व्यद्रावयः संप्रत्येकाकी शिखरमारोह यदि भवती सहास्ते किमपि कुर्याम क्वापि गच्छेयम् अहम् त्वया सह अनेनैव देहेन सर्वमपि मायया पिहितम् सुबंधो जल भ्रातर्व्योम निबद्धेश भवता अंत्यः प्रणामांजलि युष्मत्संग वशोपजात सुकृत स्फार स्फुरन निर्मल ज्ञानापास्त समस्त मोह महिमा लिए परब्रह्मणि मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न जाहं तेष्वस्थितः
यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। इहैव स्थातुमिच्छामि यद्यनुमन्यसे। अग्निः सर्वं दहति च पावयति च, किमिह निवसेयम्? कोऽहं निवारयितुं? तदिदं विश्वं त्वत्कृते, स्वीकुरु यद्यदिच्छसि। नेच्छामि किमपि, भवानिव बन्धमुक्तो भवितुमिच्छामि। उभूषा हि दुःखभूमिः, यदि इच्छैव नास्ति नास्ति मुक्ति इच्छापि, काले सर्वं सम्पद्यते। प्लवमानैव नेयं पृथिवी, काचित् पृच्छति श्वेताम्बरा किमनुजया पृथिव्या प्रेषितः इति। चकितः पश्यामि प्रवहन्ती वारिधारा, अहो न निमज्जामि तस्याम्। प्लवमान एवास्मि, प्लवमानः अतीत्य पञ्चभूतानि, प्लवमानः अतीत्य पञ्चभूतानि। दूरे रोदसोरन्तराले ज्योतिरिव पश्यामि, तत्र गन्तव्यम्। विशालहृदयः कश्चिन्नरः, पृच्छन् बहून् प्रश्नान्, क्षपयन् शक्तिसञ्चयम्। नहि नहि, कायेन अस्मान् अतिगतोऽपि मनसा लीलायत इव। न सुलभोऽयं पन्थाः, गन्तव्यं तेन मर्त्यादमर्त्यम्। नयनीयोऽयम् इयमस्य चरमा परीक्षा। माये यदा खाद्यमास्वादितं तदैव आशंकितं
युष्मदागमनम् अयुक्तमाचरितम् न पुनर्जातु कुर्याम् अपसरता अपसरता नहि यूयम् न गच्छता अहमेव दूरम् अपसरामि लब्धा दिव्य दृष्टि रोदसोरंतराले यद्दिव्यं ज्योतिः तं पन्थानं पतितुमुत्कंठते चेतः कथं विद्यामहं योगिनो त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन् माया विस्तरेणात्मनो योगं विभूतिर्च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतन व्यवहितोऽसि केवलं मायया न तावता जितं त्वया यदि जिगीषसि मायां विजयस्व तावत् पञ्चतन्मात्राः
ग्रहीतेन चित्तेन चराचर निरीक्षणं चराचर निरीक्षणं अहो मांसलौ बाहु आह मधुरतरम् अभविष्यत् यदि तदानीमेव तव परिरम्भसुखम् अन्वभविष्यम् तरुणौ मे परिवर्धमानौ परिवर्तुलौ च कुचौ अधरश्च सुधा मधुरः बहवः समास्वदन्त नतेषु तावान् पुरुषकार आसीत् यथा त्वयि यदि तदा मिलनमभविष्यत् अभविष्यः निर्वृतिनिमग्नः इदानीमपि तामेव निर्वृतिमनुभवामि सत्यं न मया तर्हि निकृता ते महत्वाकांक्षा नैव न मे जातु महत्वाकांक्षा आम् आजननादावां सहैव वर्तावहे न कदाप्यभाषताः किमपि कांक्षा विषये यदा त्वं विकसत्यौवना नवं नवमन्यदेवासीत् ते शरीरं यत्र क्व वा पश्यन्ति येन केन वा भाषमाणा मां विस्मृतवती तेन निरधारयं त्वां विहाय दूरं गन्तव्यमिति अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मां इच्छाप्तुं धनं जय दोलायते मनः जगति च भगवति च अभ्यासेन तु निरन्तरेण शक्यं नियन्तुम् किमेतैः पुष्पैः नालं करोषि किमारक्तं मुखं किं नृत्यसि मम पुरतो निखिलां निशाम् पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजां गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् पाठं भानोर्निशायाम् अतिशयः प्रेम अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि
नैव किञ्चित् करोति सः। रूपमिदं शरणं गतम्। अदम्या आकर्षण शक्ति। भवती माता पृथिवी सर्वोऽपि त्वां परिरब्धुमिच्छति, अहं तु दूरात् उत्सृक्षामि। स्पर्शोऽयं शरणं गतः। किमिति पुनः पुनः प्रमात्यते, न खलु सुशकः कर्मपाशाद् विमोकः। काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः, मोहाद्गृहीत्वा असद्ग्राहा प्रवर्तन्ते अशुचिव्रताः। देहि मे तव रसं च गन्धं च। रसोऽयं शरणं गतः, गन्धोऽयं शरणं गतः। अम्बा, तारय मां, दर्शय मे पन्थानम्। तमेव
शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। वत्स अतीत्य अनाहतं च विशुद्धिं च आज्ञाचक्रं गतोसि संप्रति अपावृतस्ते पन्थाः ब्रह्मदर्शनाय ब्रह्मदर्शनाय ब्रह्मदर्शनाय। फल्गु पार्थिवम् औन्नत्यम् को जानीते अनन्ते अस्मिन्नाकाशे किं किमद्भुतम् निहितमिति। मन्यसे यदि तच्छक्यम् मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। Thank you.
शतशोध सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् दंष्ट्राकराणानि च ते मुखानि दृष्ट्वैव कालानल संनिभानि दिशो न जाने न लभे च शर्मा त्रसीद देवेश जगन्निवास नभस्पृशं दीप्तमनेकवर्णं व्याताननं दीप्त विशालनेत्रं दृष्ट्वा हित्वा व्यधितान्तरात्मा हृदिं न विन्दामि शमं च विष्णो आख्याहि मेको भवानुग्ररूपः नमोऽस्तु ते देव वरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यौ न हि प्रजानामि तव प्रवृत्त्यौ सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव पितामह अनिच्छन्नपि पलादहं युद्धाय नियोजितः अनिवारणीयं तत् सम्प्रत्यापतितम् आशीर्भिः अनुगृह्णातु भवान् धर्मस्तव धर्मस्तव
विजेश्य धर्मस्तव विजेश्य धर्मस्तव विजेश्य धर्मस्तव विजेश्य धर्मस्तव यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम।